नमः जनभाषायै संस्कृताय मित्राणि श्रीगुरुवे नमः वन्दे वेदमातरम्। आज हम अदादिगण की धातुओं का वाचन करेंगे। इससे पूर्व हम भादिगण की 1166 धातुओं का वाचन कर चुके हैं। येनाक्षरसमाम्नाय अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। नमः पाणिनये। अदभक्षणे अदादिः परस्मैपदी सकर्मकः अनिट् हन् हन् हिंसागत्योः अदादिः परस्मैपदी सकर्मकः अनिट् दुष् दुष् अप्रीतौ अदादिः उभयपदी सकर्मकः अनिट् दुह दुह प्रपूरणे अदादिः उभयपदी द्विकर्मकः अनिट् दिह दिह उपचये अदादिः उभयपदी अकर्मकः अनिट् लिह लिह आस्वादने अदादिः उभयपदी सकर्मकः अनिट् चक्ष चक्षुंवक्तायां वाचि अदादिः आत्मनेपदी सकर्मकः सेट् ईर् ईर्गतौ कम्पने च अदादिः आत्मनेपदी सकर्मकः सेट् ईड् ईड् स्तुतौ अदादिः आत्मनेपदी सकर्मकः सेट् ईश ईश ऐश्वर्ये अदादिः आत्मनेपदी अकर्मकः सेट् आस आस उपवेशने अदादिः आत्मनेपदी अकर्मकः सेट् शास साशु इच्छायाम् अदादिः आत्मनेपदी सकर्मकः सेट् वस वस आच्छादने अदादिः आत्मनेपदी सकर्मकः सेट् कंस कसिगतिशासनयोः अदादिः आत्मनेपदी सकर्मकः सेट् कस कसगतिशासनयोः अदादिः आत्मनेपदी सकर्मकः सेट् कष कषगतिशासनयोः अदादिः आत्मनेपदी सकर्मकः सेट् निंस निषिचुम्बने अदादिः आत्मनेपदी सकर्मकः सेट् निंज अणिजिशुद्धौ अदादिः आत्मनेपदी सकर्मकः सेट् शिंज षटि अव्यक्ते शब्दे अदादिः आत्मनेपदी अकर्मकः सेट् पिंज पिचिवर्णे संपरचने अवयवे अव्यक्ते शब्दे च अदादिः आत्मनेपदी सकर्मकः सेट् पृंज प्रजिवर्णे अदादिः आत्मनेपदी सकर्मकः सेट् वृज वृजिवर्जने अदादिः आत्मनेपदी सकर्मकः सेट् वृंज वृजिवर्जने अदादिः आत्मनेपदी सकर्मकः सेट् पृच प्रचि संपरचने अदादिः आत्मनेपदी सकर्मकः सेट् सु शुं प्राणिगर्भविमोचने अदादिः आत्मनेपदी सकर्मकः वेट् शी शीं स्वपने अदादिः आत्मनेपदी अकर्मकः सेट् यु यु मिश्रणे मिश्रणे च अदादिः परस्मैपदी सकर्मकः सेट् रु रु शब्दे अदादिः परस्मैपदी अकर्मकः सेट् तु तु गतिवृद्धिहिंसासु अदादिः परस्मैपदी सकर्मकः अनिट् नु णौ स्तुतौ अदादिः परस्मैपदी सकर्मकः सेट् क्षु टुक्षु शब्दे अदादिः परस्मैपदी अकर्मकः सेट् क्षणु क्षणुते जने अदादिः परस्मैपदी सकर्मकः सेट् स्नु श्नु प्रस्रवणे अदादिः परस्मैपदी अकर्मकः सेट् ऊर्णु ऊर्णुय आच्छादने अदादिः उभयपदी सकर्मकः सेट् द्यु द्यु अभिगमने अदादिः परस्मैपदी सकर्मकः अनिट् सु शु प्रसव ऐश्वर्ययोः अदादिः परस्मैपदी सकर्मकः अनिट् कु कु शब्दे अदादिः परस्मैपदी अकर्मकः अनिट् स्तु ष्णुय स्तुतौ अदादिः उभयपदी सकर्मकः अनिट् ब्रू ब्रूय व्यक्तायां वाचि अदादिः उभयपदी द्विकर्मकः सेट् इ इणगतौ अदादिः परस्मैपदी सकर्मकः अनिट् इ इङ् अध्ययने अदादिः आत्मनेपदी सकर्मकः अनिट् इ इक् स्मरणे अदादिः परस्मैपदी सकर्मकः अनिट् वि वि गतिव्याप्तिप्रजनकान्त्यसनखादनेषु अदादिः परस्मैपदी सकर्मकः अनिट् या या प्रापणे अदादिः परस्मैपदी सकर्मकः अनिट् वा वा गतिबन्धनयोः अदादिः परस्मैपदी सकर्मकः अनिट् भा भादीप्तौ अदादिः परस्मैपदी अकर्मकः अनिट् स्ना श्ना शौचे श्ना शौचे अदादिः परस्मैपदी अकर्मकः अनिट् श्रा श्रापाके अदादिः परस्मैपदी सकर्मकः अनिट् द्रा द्राकुत्सायां गतौ अदादिः परस्मैपदी अकर्मकः अनिट् सा साभक्षणे अदादिः परस्मैपदी सकर्मकः अनिट् पा पारक्षणे अदादिः परस्मैपदी सकर्मकः अनिट् रा रादाने अदादिः परस्मैपदी सकर्मकः अनिट् ला ला आदाने
अदादिः परस्मैपदी सकर्मकः अनिट् दा दाप्लवने अदादिः परस्मैपदी सकर्मकः अनिट् ख्या ख्याप्रकथने अदादिः परस्मैपदी सकर्मकः अनिट् प्रापूरणे अदादिः परस्मैपदी सकर्मकः अनिट् माने अदादिः परस्मैपदी सकर्मकः अनिट् वच वच परिभाषणे अदादिः परस्मैपदी द्विकर्मकः अनिट् विदज्ञाने अदादिः परस्मैपदी सकर्मकः सेट् अस भुवि अदादिः परस्मैपदी अकर्मकः सेट् मृजु शुद्धौ अदादिः परस्मैपदी सकर्मकः वेट् रुदर अश्रुविमोचने अदादिः परस्मैपदी अकर्मकः सेट् स्वप्षये अदादिः परस्मैपदी अकर्मकः अनिट् श्वस्प्राणने अदादिः परस्मैपदी अकर्मकः सेट् अनप्राणने अदादिः परस्मैपदी अकर्मकः सेट् जक्षभक्षहसनयोः अदादिः परस्मैपदी सकर्मकः सेट् जाग्रिनिद्राक्षये अदादिः परस्मैपदी अकर्मकः सेट् दरिद्रादुर्गतौ अदादिः परस्मैपदी अकर्मकः सेट् चकास्त्रीदीप्तौ अदादिः परस्मैपदी अकर्मकः सेट् शाशु अनुशिष्टौ अदादिः परस्मैपदी द्विकर्मकः सेट् दीधिं दीप्तिदेवनयोः अदादिः आत्मनेपदी सकर्मकः सेट् वेवीङ्गतिव्याप्तिप्रजनकान्त्यसनस्वादनेषु अदादिः आत्मनेपदी सकर्मकः सेट् स्वप्ने अदादिः परस्मैपदी अकर्मकः सेट् संस्तिस्वपने अदादिः परस्मैपदी अकर्मकः सेट् वशकान्तौ अदादिः परस्मैपदी सकर्मकः सेट् चर्करीतञ्च अदादिः इति अदादिगणः। अगले पाठ में हम पुनः आपके लिए जुहोत्यादिगण की धातुएं सुनाएंगे। तब तक के लिए जयतु संस्कृतम जयतु भारतम।